लिब्रे आफीस् रैटर् मध्ये फाइण्ड एण्ड रिप्लेस इति विषयकेऽस्मिन् पाठे स्वागतम्। अस्मिन् पाठे वयं फाइण्ड अपि च रिप्लेस, स्पेल् चेक्, ऑटो करेक्ट इत्यादि विषयान् ज्ञास्यामः। अत्र वयम् अस्माकम् आपरेटिंग सिस्टम् रूपेण GNU/लिनक्स अपि च लिब्रे आफीस् सूट् 334 इत्यस्य उपयोगं कुर्मः। अधुना रैटर् मध्ये फाइण्ड एण्ड रिप्लेस इति पिञ्जविषये ज्ञास्यामः। वैशिष्ट्यमिदं पदानि अन्विषति अपि च सम्पूर्णसञ्चिकायां तानि पुनरादधाति। उदाहरणसहितम् इतोप्यधिकं ज्ञास्यामः। तन्निमित्तं प्रथमं resumeओड्ट् इति सञ्चिकाम् उद्घाटयामः। अधुना एदित् नुत्वा अनन्तरं फाइण्ड एण्ड रिप्लेस इत्यत्र नुदन्तु। अथवा स्टैण्डर्ड् टूल बार मध्ये विद्यमानं पिञ्जं नुदन्तु। सेऽर्च फोर अपि च रिप्लेस विथ इति स्थानयुता संवादपेटिका दृश्यते। भवन्तः यत् पदम् अन्वेष्टुमिच्छन्ति तत् पदं सेऽर्च फोर इत्यस्मिन् स्थाने उल्लिखन्तु। उदाहरणार्थं सञ्चिकायां विद्यमानं रमेश इति पदम् अन्वेष्टव्यम्। तर्हि सेऽर्च फोर इत्यत्र रमेश इति टङ्कयित्वा अनन्तरं फाइण्ड आल इत्यत्र नुदन्तु। अधुना पश्यन्तु, भवतां सञ्चिकायां यत्र यत्र रमेश इति पदानि सन्ति तानि पदानि उद्वर्णितानि सन्ति। पदस्यास्य स्थाने यत् पदं पुनराधर्तुमिच्छामः तत् पदं रिप्लेस विथ इत्यत्र उल्लिखन्तु। उदाहरणार्थं वयं सञ्चिकायां यत्र रमेश इति अस्ति तत्र सर्वत्र मनीष इति पुनराधातुम् इच्छामः। तर्हि वयं रिप्लेस विथ इत्यत्र मनीष इति टङ्कयामः। अधुना रिप्लेस आल इत्यत्र नुदामः। पश्यन्तु, अस्यां सञ्चिकायां यत्र यत्र रमेश इति आसीत् तत्र तत्र मनीष इति परिवर्तितमस्ति। संवादपेटिकायाः अधः मोरे आप्शन्स् इति पिञ्जः दृश्यते, तस्योपरि नुदन्तु। मोरे आप्शन्स् इत्यत्र फाइण्ड एण्ड रिप्लेस इति वैशिष्ट्यस्य निर्दिष्टविकल्पानां सूची अस्ति। तत्र बैकवर्ड्स् इति विकल्पः लेखे आरोहणक्रमेण अन्विषति। करेंट सिलेक्शन ओन्ली इति विकल्पः अस्माभिः चिते लेखे अन्विषति। अस्मिन् प्रगतविकल्पाः अपि सन्ति, यथा रेग्युलर एक्सप्रेशन्स्, सेऽर्च फोर स्टाइल्स् इत्यादयः। संवादपेटिकायाः दक्षिणपार्श्वे इतोपि विकल्पत्रयमस्ति। ते एट्रिब्यूट्स्, फॉर्मेट् अपि च नो फॉर्मेट्। एते अस्मभ्यं फाइण्ड रिप्लेस इत्येताभ्याम् आवश्यकान् बहुसौविध्ययुतान् विकल्पान् प्रापयति। अधुना एतां पिदध्मः। एतान् वयम् अग्रिमस्तरे पठामः। फाइण्ड एण्ड रिप्लेस इत्यस्य विषये अध्ययनानन्तरं वयं लिब्रे आफीस् मध्ये स्पेल् चेक् इत्यस्य साहाय्येन शब्दानां परिशीलनं कथमिति ज्ञास्यामः। अयं विकल्पः सञ्चिकायाः सम्पूर्णे अथवा चिते लेखभागे विद्यमानान् शब्दान् परिशीलयितुम् उपयुज्यते। अयं विकल्पः तत्काले कर्सर यत्र अस्ति ततः आरभ्य सञ्चिकान्तम् अथवा चितं लेखभागम् आन्तं परिशीलयति। अनन्तरं यदि भवन्तः पुनः चयनं कुर्वन्ति तर्हि अयं विकल्पः पुनः सञ्चिकायाम् आरम्भतः परिशीलयति। स्पेल् चेक् इति विकल्पः शब्दस्थान् अक्षरदोषान् अन्विषति, अज्ञातपदम् अस्माकं पदकोशे स्थापयति च। अधुना विकल्पस्यास्य कार्यान्वयनं पश्यामः। विकल्पोऽयं प्रतिभाषां भिद्यते। उदाहरणार्थं मेन्यु बार मध्ये टूल्स् इत्यत्र नुत्वा ऑप्शन्स् इति नुदन्तु। अधुना दृश्यमानायां संवादपेटिकायां लैंग्वेज सेटिंग्स् इत्यत्र नुत्वा अनन्तरं लैंग्वेजेस् इत्यत्र नुदन्तु। तत्र विकल्पस्य अधः यूजर इंटरफेस इत्यत्र इंग्लिश USA इति विकल्पः उत्सर्गरूपेण अस्ति इति दृढीकुर्वन्तु। तस्य अधः लोकेल सेटिंग इत्यत्र डाउन एरो मार्क नुत्वा तत्र इंग्लिश USA इति विकल्पं नुदन्तु। अधुना डिफॉल्ट् लैंग्वेजेस् फोर डॉक्युमेंट्स् इति शीर्षकस्य अधः विद्यमानं वेस्टर्न इति स्थाने उत्सर्गभाषारूपेण इंग्लिश इंडिया इति अस्ति। इंग्लिश इंडिया इत्येतस्य कृते पदपरिशीलनाय शब्दकोशः नास्ति इत्यतः वयं भाषां इंग्लिश USA इति परिवर्तयामः। अतः वेस्टर्न इत्यत्र डाउन एरो नुत्वा तत्र इंग्लिश USA इति विकल्पं नुदन्तु। अन्ते च ओक पिञ्जं नुदन्तु। अधुना वयं स्पेल् चेक् इति वैशिष्ट्यम् इंग्लिश USA इत्यस्मै कथम् अन्वेति इति द्रष्टुं सज्जाः स्मः। स्पेलिंग एण्ड ग्रामर इति वैशिष्ट्यम् उपयोक्तुम् ऑटो स्पेल् चेक् इति विकल्पः सक्रियः अस्ति इति दृढीकुर्वन्तु। यदि निष्क्रियः तर्हि टूल बार मध्ये ऑटो स्पेल् चेक् इति पिञ्जं नुदन्तु।
अस्माकं resume.odt इति सञ्चिकायां मदर्स ऑक्युपेशन इत्यत्र वयं हाउसवाइफ इति पदं ह्यूजवाइफ इति दोषेण टङ्कयित्वा स्पेस बार नुदामः। दोषयुक्तपदस्य अधः वयं रक्तरेखां द्रष्टुं शक्नुमः। अधुना ह्यूजवाइफ इति पदस्य उपरि कर्सर संस्थाप्य स्टैण्डर्ड टूलबार मध्यस्थं स्पेलिंग एंड ग्रामर इति चित्रकं नुदन्तु। अधुना वयं तत्पदं नोट् इन् डिक्शनरी इत्यत्र पश्यामः। दोषयुतं पदं रक्तवर्णेन उद्वर्णितम् अस्ति। तस्य अधः सजेशन्स् इत्यत्र समीचीनानि पदानि दृश्यन्ते। ततः वयं यदिश्यते तत् चेतुं शक्नुमः। सजेशन्स् कोष्ठके हाउसवाइफ इति पदस्योपरि नुत्वा चेंज पिञ्जं नुदन्तु। अधुना दृश्यमानसंवादपेटिकायां ओक नुदन्तु। अधुना पश्यन्तु सञ्चिकायां सुष्ठुपदं दृश्यते। इदानीं परिवर्तनमिदं पूर्ववत् कुर्मः। प्रकृतं वयं ऑटोकरेक्ट इति अपरं स्टैण्डर्ड टूलबार विषये ज्ञास्यामः। ऑटोकरेक्ट इति वैशिष्ट्यं स्पेलचेक इत्यस्य अग्रिमप्रारूपमस्ति। इदं मेन्युबार मध्ये फॉर्मेट् इति विकल्पस्य ड्रॉप डाउन मेन्यू मध्ये उपलभ्यते। वैशिष्ट्यमिदं सञ्चिकां स्वयं सम्यक् व्यवस्थापयति। एते विकल्पाः ऑटोकरेक्ट ऑप्शन्स् इत्यस्य नोदनेन चिताः भवन्ति। अधुना ऑटोकरेक्ट इति संवादपेटिका उद्घटते। ऑटोकरेक्ट इति वैशिष्ट्यं यथा यथा भवन्तः टङ्कयन्ति तथा तथा पदानि सम्यक् करोति। ऑप्शन्स् इत्यत्र भवन्तः यान् विकल्पान् चितवन्तः तदनुसारं परिष्कारः भवति। तत्र डिलीट स्पेसेस् एट द एंड and beginning of paragraph, ignore double spaces इत्यादि विकल्पाः सन्ति। अतः उदाहरणद्वारा ते कथं कार्यं कुर्वन्ति इति पश्यामः। अस्माकं रेज्यूमे इति सञ्चिकायां क्वचित् पदपदान्तरे वयं एकं स्पेस दद्मः, अपि च क्वचित् 2 अथवा 3 स्पेस दद्मः। अधुना सम्पूर्णं लेखं चिनुमः। मेन्युबार मध्ये फॉर्मेट् पिञ्जं नुदामः। अनन्तरं क्रमेण ऑटोकरेक्ट अपि च ऑटोकरेक्ट ऑप्शन्स् इत्यस्य उपरि नुदन्तु। तत्र ऑप्शन्स् टैब नुदन्तु। तत्र इग्नोर डबल स्पेसेस् इति चित्वा ओक पिञ्जं नुदन्तु। अधुना यदा भवन्तः टङ्कयन्ति तदा स्पेस द्वयं टङ्कितं न भवति। अधुना वयं मनीष इति नाम्नः पुरतः कर्सर स्थापयामः। अधुना कीलफलके वारद्वयं स्पेस बार नुदामः। पश्यन्तु कर्सर एकवारमेव चलति, अर्थात् स्पेस द्वयस्य कृते अवकाशं न प्रयच्छति इति। एकं स्पेस नुत्वा अनन्तरम् उपनामत्वेन कुमार इति टङ्कयामः। ऑटोकरेक्ट इति वैशिष्ट्यस्य साहाय्येन संक्षिप्तं पदमुपयुज्य दीर्घलेखं टङ्कयितुं शक्नुमः। एवं करणेन अस्माकं टङ्कणसमयः रक्षितः भवति। उदाहरणार्थम् अस्माकं resume.odt सञ्चिकायां कतिचन पदानि बहुवारं पुनरागतानि स्युः। तानि प्रतिवारं यदि टङ्कयामः तर्हि टङ्कणगतिः मन्दा भवितुमर्हति। उदाहरणार्थं दिस् इस् अ स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इति वाक्यम् अस्माकं सञ्चिकायां टङ्कनीयमिति चिन्तयामः। एतादृशसन्दर्भे वयं वाक्यमिदं सङ्क्षेपयितुं शक्नुमः। सः सङ्क्षेपः स्वयं दीर्घपदगुच्छरूपेण विस्तृतः भवति। तर्हि वयं एसटीपी इति सङ्क्षेपः कथं स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इति विस्तृतः भवति इति पश्यामः। अधुना मेन्युबार मध्ये फॉर्मेट् इत्यस्य उपरि नुत्वा तत्र ऑटोकरेक्ट इत्यत्र गत्वा अनन्तरं ऑटोकरेक्ट ऑप्शन्स् इत्यत्र नुदन्तु। अधुना दृश्यमानायां संवादपेटिकायां रिप्लेस इति ट्याब नुदन्तु। स्वभाषाचयनाय इंग्लिश USA इति अस्ति वा इति परिशीलयन्तु। अधुना रिप्लेस इत्यत्र संक्षेपम् अर्थात् एसटीपी इतीदं टङ्कयन्तु। विथ इत्यत्र विस्तारम् अर्थात् स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इति टङ्कयन्तु। संवादपेटिकायां न्यू इति पिञ्जं नुदन्तु। भवन्तः तं विस्तारं रिप्लेसमेंट कोष्ठके अस्ति इति द्रष्टुं शक्नुवन्ति। अधुना ओक पिञ्जं नुदन्तु। अधुना वयं दिस् इस् अ एसटीपी इति टङ्कयित्वा यदा स्पेस बार नुदामः तदा एसटीपी इति संक्षेपः स्पोकेन ट्यूटोरियल् प्रोजेक्ट् इति विस्तृतः भवति। वैशिष्ट्यमिदं यदा सञ्चिकायां किञ्चन दीर्घं वाक्यं बहुवारं पुनरावर्तयति तदा सहायकं भवति।
अधुना परिवर्तनानि पूर्ववत् कुर्मः। इदानीं वयं पाठस्यान्तं प्राप्तवन्तः। सारांशरूपेण यदि वक्तव्यं तर्हि एतावत्पर्यन्तं वयं फाइण्ड अपि च रिप्लेस, स्पेल चेक, ऑटोकरेक्ट इत्यादि वैशिष्ट्यानि ज्ञातवन्तः। भवद्भ्यः किञ्चन नियतकार्यम्। अधः विद्यमानं लेखं राइटर मध्ये टङ्कयन्तु। This is a new document. The document deals with find and replace. अधुना document इति पदं find replace वैशिष्ट्यम् उपयुज्य file इति परिवर्तयन्तु। भवतां सञ्चिकायां text इति पदं txt इति रिप्लेस कुर्वन्तु। टेक्स्ट् इत्यस्य दोषं परिहर्तुं स्पेल चेक वैशिष्ट्यम् उपयुज्यताम्। English USA इतीदं भवताम् उत्सर्गभाषात्वेन उपयुज्यताम्। ऑटोकरेक्ट वैशिष्ट्यम् उपयुज्य This is LibreOffice Writer इति वाक्याय TLW इति संक्षेपं दत्त्वा परिशीलयन्तु। अधस्थे लिंक मध्ये विद्यमानं वीडियो स्पोकेन ट्यूटोरियल् इत्यस्य सारांशं वदति। यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि इदम् अवचित्य पश्यन्तु। अयं प्रकल्पः स्पोकेन ट्यूटोरियल् उपयुज्य कार्यशालां चालयति। ये च ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि दीयते। अधिकं ज्ञातुं contact@spoken-tutorial.org इति अणुसङ्केताय लिखन्तु। स्पोकेन ट्यूटोरियल् प्रकल्पः टाक् टु अ टीचर इति प्रकल्पस्य भागः अस्ति। प्रकल्पमिमं राष्ट्रियसाक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। पाठस्यास्य अनुवादकः प्रवाचकश्च IIT बाम्बेतः वासुदेवः। धन्यवादः।